श्री गुरुभ्यो नमः। हरि ओम। भोः प्रियाः संस्कृताध्ययनरताः सुसंस्कृताः श्रद्धालवः संस्कृतबालाः परिप्रश्नेन भाषाध्ययनम् इत्याख्यायां मालिकायाम् अद्य अहं सुबन्तरूपाणां विषये कांश्चन प्रश्नान् प्रष्टुम् इच्छामि। भवन्तः तत्र विद्यमानान् विकल्पान् दृष्ट्वा युष्माकं ज्ञानं वर्धयन्तु। अनन्तरम् अहम् उत्तराणि वदिष्यामि। तद् अवलोक्य कति अंकाः प्राप्ताः इति अन्ते मां कृपया सूचयन्तु। कुतो विलम्बः? शुभमस्तु। पत्रेण पुस्तकेन वा सिद्धाः भवन्तु। अत्र विद्यते मम प्रश्नः। प्रथमः प्रश्नः, सुबन्तस्य मूलरूपम् एतेषु चतुर्षु विकल्पेषु सुबन्तस्य मूलरूपं किं भवेत्? अ प्रातिपदिकम्, इ नामपदम्, उ धातुः, ऋ तिङन्तः। एतेषु सुबन्तस्य मूलरूपं किम् इति युष्माभिः वक्तव्यं। विचिन्त्य उत्तरं चिनुत। अस्तु, चिन्तनकालः अतीतः। इदानीम् उत्तरं जानन्तु। अत्र विद्यते साधूत्तरं प्रातिपदिकं भवति सुबन्तस्य मूलरूपं। पदनिर्माणे मूलरूपं भवति प्रातिपदिकं। द्वितीयं प्रश्नम् अत्र दर्शयामि। प्रश्नः आगतः, चत्वारः विकल्पाः अपि आगताः सन्ति। एवं वर्तते प्रश्नः, सुप्रत्ययानां संख्या कति सुप्रत्ययाः सन्ति इत्यर्थः। अ 18, इ 21, उ 22, ऋ 10 सुप्रत्ययानां संख्या इति मम प्रश्नः। प्रायः उत्तरं प्राप्तम् इति भावयामि। इदानीं दर्शयामि साधूत्तरम्। अत्र विद्यते इ विकल्पे 21 इति। स्वौजसमोच्छष्टाभ्यां भिस्ङेभ्यां भिस्ङसिभ्यां भिस्कसोसां ञौ सुप् इति सुप्रत्याहारे 21 प्रत्ययाः भवन्ति। विभक्ति प्रत्ययाः भवन्ति ते। अस्तु, इदानीं तृतीयं प्रश्नं पश्यामः। एतद् द्वितीया विभक्तिरूपम् अस्ति। द्वितीया विभक्तिरूपम् अत्र एतेषु चतुर्षु विकल्पेषु किमस्ति? अ गच्छन्, इ भवान्, उ हरयः, ऋ पितॄन्। अत्र विद्यमानेषु चतुर्षु विकल्पेषु साधूत्तरं किं? द्वितीया विभक्तिरूपं किमस्ति इति मम प्रश्नः। चिन्तनसमयः अतीतः। इदानीम् उत्तरं दर्शयामि। ऋ पितॄन् इति द्वितीया विभक्तिरूपं भवति। ऋकारान्त पुंलिङ्ग पितृशब्दस्य द्वितीया विभक्तौ बहुवचने एवं रूपं सिद्ध्यति अस्ति। अत्र चतुर्थः प्रश्नः युष्माकं पुरतः। रामः रामेषु योगी। अत्र रिक्तस्थाने किं पदं भवेत्? चतुर्थं पदं विचिन्त्य चिनुत। अ योगसु, इ योगीषु, उ योगिषु, ऋ योगषु। रामः रामेषु। प्रथम द्वितीय पदयोः मध्ये कः सम्बन्धः विद्यते तदनुसृत्य तृतीयं पदं दृष्ट्वा चतुर्थं पदं चिनुत। अस्तु, समयः अतीतः। अत्र विद्यते साधूत्तरं। सामान्यतः वयं चिन्तयामः इ योगीषु इति, तथा नास्ति। पश्यत, उ योगिषु, यतः नकारान्तः पुंलिङ्गः योगिन् शब्दः भवति। प्रथमा विभक्तौ योगी इति भवति। योगी योगिनौ योगिनः। सप्तम्यां विभक्तौ योगिनि योगिनोः योगिषु इति भवति। अस्तु, अत्र विद्यते पञ्चमः प्रश्नः युष्माकं पुरतः। साधूत्तरं विचिन्त्य चिनुत। चत्वारः विकल्पाः सन्ति। गो शब्दस्य सप्तमी विभक्तिरूपं कथम् इति मम प्रश्नः। जिज्ञासा वर्तते। भवन्तः उत्तरं विचिन्त्य लिखित्वा सिद्धाः भवत।
गो इ गवे उ गवाम ऋ गवि एतेषु साधूत्तरं किम्? चिन्तनकालः अतीतः। इदानीं साधूत्तरं भवति ऋ गवि गोशब्दस्य सप्तम्येकवचनरूपं गवि गवोः गोषु। अस्तु, इदानीं षष्ठः प्रश्नः अत्र विद्यते युष्माकं पुरतः। रुचिशब्दः, रुचिशब्दः अ पुंलिङ्गः वा, इ नपुंसकलिङ्गः वा, उ स्त्रीलिङ्गः वा, ऋ अव्ययं वा? अत्र पश्यत चत्वारः विकल्पाः युष्माकं साहाय्यार्थम् अहं यच्छन् अस्मि। भवन्तः तेषु चतुर्षु विकल्पेषु साधूत्तरं चित्वा लिखित्वा सिद्धाः भवता। इदानीम् उत्तरं दर्शयामि। स्त्रीलिङ्गः, रुचिशब्दः स्त्रीलिङ्गः भवति। अस्तु, सप्तमः प्रश्नः एवं विद्यते युष्माकं पुरतः। वाच्शब्दस्य षष्ठी विभक्ति बहुवचनरूपं कथम्? अ वाचाम्, इ वाचानाम्, उ वाचः, ऋ वाक्षाम्। वाच् शब्दस्य षष्ठी विभक्ति बहुवचनरूपं कथम् इति मम प्रश्नः। स्वयं चिन्तनं कृत्वा सिद्धाः भवन्तु, उत्तरं लिखित्वा। अस्ति अत्र अवाचाम् इति भवति षष्ठी विभक्तिरूपं वाच् शब्दस्य बहुवचने। अष्टमः प्रश्नः एवमस्ति अत्र युष्माकं पुरतः। मधुशब्दस्य चतुर्थी विभक्तेः एकवचनरूपं कथं भवेत् इति। मधुशब्दः अ मधुवे, इ मधुने, उ मधवे, ऋ मधने। एतेषु चतुर्षु विकल्पेषु मधुशब्दस्य चतुर्थी विभक्तिरूपम् एकवचनरूपं किमस्ति इति सूचयतः। अस्तु, इदानीम् उत्तरं दर्शयितुं समयः आगतः अस्ति। उकारान्त नपुंसकलिङ्गशब्द मधुशब्दस्य चतुर्थी विभक्तौ एकवचनरूपं मधुने इति भवति। मधुने, मधुभ्यां, मधुभ्यः इति। नवमः प्रश्नः अत्र युष्माकं पुरतः वर्तते। अत्र विजातीयं पदं किं? समूहेतरं पदं। चतुर्षु विकल्पेषु अयं शब्दः नान्तर्भवेत् इति युष्माकम् अभिप्रायः। अ वृक्षः, इ मनः, उ विद्वान्, ऋ जनकः। अत्र विजातीयं पदं किम् इति मम प्रश्नः। सम्यक् चिन्तनं कुर्वन्तु, उत्तरं लिखन्तु। अत्र विद्यते साधूत्तरं मनः। किमर्थम्? अत्र अन्ये सर्वे त्रयः शब्दाः पुंलिङ्गशब्दाः सन्ति। मनः यद्यपि अन्ते विसर्गः अस्ति, सामान्यतः ये आरम्भस्तरीयाः भवन्ति, संस्कृताध्ययने उत्सुकाः तादृशाः भवन्ति बालाः, ते सामान्यतः दोषं कुर्वन्ति। यत्र विसर्गः अस्ति तत्र पुंलिङ्गपदम् इति भ्रान्तिः भवति। अतः एतादृशः प्रश्नः मया पृष्टः। अस्तु, इदानीं दशमः प्रश्नः अत्र विद्यते। अत्र एकवचनं रूपं किम्? एतेषु चतुर्षु एकम् एकवचनरूपम् अस्ति। किं तत् रूपं? कः विकल्पः साधुः इति भवन्तः चिन्तयन्तु। अ करिणोः, इ पितरौ, उ कवौ, ऋ जगति। अत्र एकवचनं रूपं किम्? अस्तु, इदानीम् उत्तरं दर्शयामि। पश्यत, अत्र विद्यते। युष्माकम् उत्तरं साधु वा असाधु वा चिन्तयन्तु। कवौ इति एकवचनरूपं कविशब्दस्य सप्तम्यां विभक्तौ एवं रूपं सिद्ध्यति। सामान्यतः आरम्भस्तरे ये भवन्ति ते चिन्तयन्ति औ यत्र भवति रामः रामौ रामाः द्विवचनम् इति चिन्तयन्ति। सर्वत्र तथा न भवति इति ज्ञातव्यम्। एकादशः प्रश्नः युष्माकं पुरतः विद्यते। अत्र शुद्धं रूपं किम्? अत्र त्रयः विकल्पाः अशुद्धाः सन्ति। एकः एव विकल्पः शुद्धरूपं दर्शयति। सः विकल्पः कः इति मम प्रश्नः। अ सरिताम्, इ मतिनाम्, उ रमणाम्, ऋ गुरुणाम्। शुद्धं रूपं
अत्र विद्यते असरितां। सरित् शब्दस्य षष्ठी विभक्तौ बहुवचने एवं रूपं सिद्ध्यति। सरिता इति पदमपि श्रूयते, तत्रापि द्वितीया विभक्तौ एकवचने सरिताम् इत्यपि सिद्ध्यत्येव। अस्तु, द्वादशः प्रश्नः युष्माकं पुरतः। अत्र विजातीयं पदं किम् इति मम प्रश्नः। अत्र एतेषु चतुर्षु विकल्पेषु किं पदम् अत्र समूहेनान्तर्भूतं भवति इति विचिन्त्य उत्तरं लिखन्तु, अनन्तरं वदन्तु। अत्र विजातीयं पदं किम्? अस्तु, समयः अतीतः विद्यते। अत्र साधूत्तरं भवति ऋ-धेनौ, यतः अन्यानि सर्वाणि पदानि वध्वौ, सरितौ, रुचि इति त्रीणि पदानि द्विवचने सन्ति, किन्तु धेनौ इति एकवचने एव विद्यते। धेनौ, धेन्वोः, धेनुषु इति सप्तम्यां विभक्तौ धेनुशब्दस्य रूपम्। अस्तु, अग्रिमः प्रश्नः अत्र विद्यते। त्रयोदशः प्रश्नः। अस्मत् शब्दस्य चतुर्थी विभक्तेः एकवचनरूपं कथम् इति मम प्रश्नः। अत्र सन्ति चत्वारः विकल्पाः। अ अस्मै, इ तुभ्यं, उ मह्यं, ऋ अमुष्मै। एतेषु चतुर्षु विकल्पेषु चतुर्थी विभक्तेः एकवचनरूपम् अस्मत् शब्दस्य किं भवति? चयनं कुरुत। समयः अतीतः अस्ति। अत्र दर्शयामि साधूत्तरम्। उ मह्यं, मह्यं मे आवाभ्यां नौ, अस्मभ्यं नः। अत्र उत्तरं ज्ञातम् इति भावयामि। चतुर्दशः प्रश्नः अत्र विद्यते। नामन् शब्दस्य षष्ठी विभक्तेः बहुवचनरूपं कथम् इति मम प्रश्नः। नकारान्त नपुंसकलिङ्गनामन् शब्दस्य षष्ठी विभक्तेः बहुवचनरूपं कथम्? अ नामस्य, इ नामानाम्, उ नामनां, ऋ नाम्नाम्। एतेषु षष्ठी विभक्तेः बहुवचनरूपं किम्? शीघ्रं चिनुत, उत्तरं लिखत, सिद्धः भवत। अत्र विद्यते साधूत्तरं ऋ नाम्नां। नाम्नः, नाम्नोः, नाम्नाम् इति षष्ठी विभक्तेः रूपाणि। पञ्चदशः प्रश्नः अयम् अत्र युष्माकं पुरतः। एतेषु सप्तमी विभक्तिरूपं किम्? अत्र चतुर्षु विकल्पेषु एकं सप्तमी विभक्तिरूपम् अस्ति, तद् रूपं किम्? चत्वारः विकल्पाः एवं सन्ति। अज्ञाने, इ भवते, उ योगिने, ऋ तपसे। सप्तमी विभक्तिरूपम् अत्र किम्? उत्तरम् एवमस्ति। अज्ञाने। अकारान्त नपुंसकलिङ्ग ज्ञानशब्दस्य सप्तमी विभक्तौ ज्ञाने, ज्ञानयोः, ज्ञानेषु एवं रूपाणि भवन्ति, अतः अ साधूत्तरमस्ति। षोडशः प्रश्नः युष्माकं पुरतः। अत्र दोषयुक्तं वाक्यं किं वाक्यं दोषयुक्तं भवति? चिन्तयत। अ भक्तः सरितं याति, इ अहं नामं वदामि, उ सिंहः करिणं हन्ति, ऋ गोपालः गां रक्षति। एतेषु चतुर्षु वाक्येषु किं वाक्यं दोषयुक्तं भवति? सामान्यतः वयं सम्भाषणावसरे एवं दोषयुक्तं वाक्यं वदामः। तद्वाक्यमस्ति अहं नामं वदामि। एवम् असाधु भवति अहं नाम वदामि इत्येव भवेत्, यतः नामन् शब्दः नकारान्त नपुंसकलिङ्गशब्दः अस्ति। तत्र प्रथमा विभक्तौ नाम नामनि नामानि, तथैव द्वितीया विभक्तौ अपि नाम नामनि नामानि एव भवति, अतः अहं नाम वदामि इत्येव वक्तव्यम्। अस्तु, विषयः ज्ञातः। सप्तदशः प्रश्नः आगतः। अत्र विद्यते सः संस्कृताध्ययनं कृत्वा डैश भविष्यति। अत्र साधूत्तरं चिनुत। सः संस्कृताध्ययनं कृत्वा डैश भविष्यति। अ ज्ञानी, इ ज्ञानिः, उ ज्ञानं, ऋ ज्ञानी। किमस्ति एतेषु चतुर्षु विकल्पेषु साधूत्तरं? सम्यक् चिन्तयत, उत्तरं लिखत। अस्तु, युष्माकम् उत्तरं सिद्धम्।
अहं दर्शयामि साधु उत्तरम् इदानीम् अज्ञानी सः संस्कृताध्ययनं कृत्वा ज्ञानी भविष्यति इति वयं वदामः। प्रथमा विभक्तौ एकवचने ज्ञानिन् शब्दस्य रूपं ज्ञानी इति भवति। अस्तु, इदानीम् अत्र आगतः विद्यते 18 प्रश्नः। राजसु अस्य प्रातिपदिकं किम्? राजसु इति पदमस्ति, एतस्य प्रातिपदिकं किम्? अ राज्य, इ राजान्, उ राजस्, ऋ राजन्। एतेषु चतुर्षु विकल्पेषु साधूत्तरं किम्? राजसु इति शब्दस्य प्रातिपदिकं मूलरूपं किम्? अस्तु, चिन्तनसमयः अभवत्। इदानीम् उत्तरं वक्तुं समयः आगतः अस्ति। अत्र विद्यते साधूत्तरं राजसु इत्यस्य प्रातिपदिकरूपं भवति राजन्। नकारान्तः पुंलिङ्गशब्दः राजन् शब्दः अस्ति, तस्य शब्दस्य सप्तमी विभक्तौ बहुवचने राजसु इति रूपं भवति। इदानीं 19 प्रश्नः युष्माकं पुरतः। भवान् इत्यस्य स्त्रीलिङ्गरूपं किं? भवान् कः इति वयं प्रश्नं कुर्मः। तत्र भवान् इति शब्दः अस्ति, तस्य स्त्रीलिङ्गरूपं किम्? अ भवानी, इ भवानिः, उ भवती, ऋ भवतिः। भवान् इत्यस्य स्त्रीलिङ्गरूपं कथम्? एतेषु विकल्पेषु किं साधु उत्तरम्? युष्माकम् उत्तरं सिद्धम् इति भावयामि, यतः बहुवारं वयं प्रयोगं कुर्मः। भवान् इत्यस्य स्त्रीलिङ्गरूपम् उ भवती इति साधु। अस्तु, अन्तिमः प्रश्नः 20तमः प्रश्नः अत्र युष्माकं पुरतः। तव डैश नाम किम्? तव डैश नाम किम्? एतेषु चतुर्षु विकल्पेषु साधूत्तरं चिनुत। अ मातायाः, इ मातुः, उ माता, ऋ मातस्याः। सामान्यतः व्यवहारे वयं संस्कृतसम्भाषणे एतादृशानि वाक्यानि उपयुज्य अन्यैः साकं सम्भाषणं कर्तुं प्रयत्नं कुर्मः। स्वपरिचयं वक्तुं वयं प्रयत्नं कुर्मः। तदवसरे एतादृशानि वाक्यानि भवन्ति। अत्र किं भवेत् साधूत्तरं? तव मातुः नाम किम्? सामान्यतः तव मातायाः इति उपयोगं कुर्वन्ति, दोषयुक्तं भवति वाक्यं। शुद्धं वाक्यं भवति तव मातुः नाम किम्? अत्यन्तं सन्तुष्टाः भवेयुः भवन्तः सर्वेपि, यतः अनेकान् विचारान् भवन्तः अद्य ज्ञातवन्तः। एवं पुनः पुनः एतादृश चलच्चित्राणि अथवा वीडियोस् पश्यन्तु, ज्ञानवर्धनं कुर्वन्तु। पुनः अन्यं नूतनं विचारं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं शुभमस्तु। धन्यवादः। पुनः मिलामः।